ृतीयान्ति शरणं गच्छा द्वितीयान्ति सङ्गम् शरणं गच्छामि प्रति यान्ति बुद्धं शरणं गच्छ न्ति ब्रह्म शरणम् गच्छामि प्रति यान्ति भोजनामि रमणी शिक्षापदं समानयामि न च गितवादितविशुकदर्शना जतपटिगन्ना वीरमणि शिक्षापदं समादयामि साधु साधु सन्न गन्ना गुणोपेतं गीतं कुसुमसन्तति पूजयामि मुनीदशीपादं सरोरुये दीपेन दीपेन तमदंशिन एनोपदीपं सम्भूतं पूजयामि तमो मुदम् सुगन्धिकाय वदनम् अनन्तगुणवन्दिना सुगन्दिना वन्देन पूजयामि तथागतम् गोदलं मा च सङ्ग सुगत तमु भव प्रातो दातुरङ्काय जम्बुदीते इदशफुलवरी रागलोके च गुरु स दे गोदशादिन्दे सकलदसुरिचे एष लोमादिहातु वन्दे सपेति गोदङ्गलतनुजम्बोधि चेति अङ्गमादि वन्दमि चेतीयं स बहु साधानी सोपते चित्तं साररिकदा तु भगोदी बोधरो संतसं सदा यांसमोरे न सीलं सकारी विजयमतः पातु सापय उतं सता वन्दे तं लोकनाथेन पूजित अहङ्कीते नमः स्वामी

उजुपटिपन्नो भगवतो सावत् सङ्गो न्यायपटिपन्नो भगवतो सावत् सामिति स्वामिशिपटिपन्नो भगवतो सावत् सङ्गो यदितं चारी पुरिशयुगानि अर्थ पुरी सेश भगवतो सावत् सङ्गो पावीयो पावन्नयो ञ्जलि करणीय हनोकरम् प्रियम् खेतं लोकसारति सङ्गयावजीवीतपर्यन्त स्वतं समागमो यामनिपान प्रत्या देवो वसन्तुकालेन स च सम्पद्येतु पितो भवतु लोको च राजा भवतु लम्बिको हिमाय पु सङ्गपूजाय कर्ताय शुद्धचेतस सुमो लोको हन्तु सुखी सदा लोको हन्तु सुखी सदा लोको हन्तु सुखी सदा सकलबीजं विदुरयानं देवरूपं सुजीवन् निमलचर्को गभीरघोषं गौरवर्णं सुखाय अपयचेतं निमयकामं सुरप्रदम् सुखे राजं सुलकले कन्नी मरा ङ्गति शास्त्रशास्त्री बुद्धितेज पङ्कजा नरवरारता स्वजनौदार भगवन्तं सफलभक्तय सोदार संगरी शस्त्रगरिता मनस्मृति धारिता उजारितागाधिका मार्गसाय राष्ट्रघटनाकृति शोभत्या भारति महामनो बोलति सार्थसाय शरणसमी शरणघमी शरणसंवासमी

प्रभुरांचा राजश्री शाहू महाराजांचा महात्मा ज्योतिबा फुलेंचा भगवान बुद्ध त्यांच्या धर्म ग्रंथांचा बोधी वृक्षाचा भिक्षु लक्ष्मी संघाचा पंचशील ध्वजाचा अखिल विश्वाचा जय